ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। 7:05 ବର୍ତ୍ତମାନ ଦ୍ୱାର ଖୋଲିବ। 7:05 ଦ୍ୱାର ଖୋଲିବା ଟାଇମିଂ କହିବେ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। गजानन भूतगणाधिसेवितं कपि तथ जम्बूफलचारुभक्षणम् उमासुतशोकविनात्रे अम्बिके भास्करे तथा भिन्नं भिन्नं न कर्तव्यं पञ्चदेवा नमस्तु ते। नीलाद्रिनाथं जगतम् अधीशं सीतस्वरूपं शरण्यकनाथं श्रीनीलं गोत्राधिपतिः वरेण्यं सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यं। मन्माथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मद आत्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुविष्णु च नीलाञ्चलनिवासाय जगन्नाथाय ते नमः। अनाथस्य जगन्नाथ नाथ पङ्गुलङ्घ ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। वन्दे परमानन्दमाधवम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वमङ्गल्यमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमस्तु ते। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरश्च श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतावरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये। औषधे चिन्तयते विष्णु भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं नारायणं तनोत्यागे श्रीधरं प्रियासङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नरसिंहश्च पावके जलशायिनं जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं च जारे हरे वैकुण्ठवामनं हरे मुरारी मधुकैटवारी गोविन्द गोपाल मुकुन्द शैले जगदीश नारायण कृष्ण विद्या। जय श्री सुदर्शन भगवान। पतितानं पतितोऽहं त्वमेव पापहारक पावन पुरुषा देहि मे निश्चला विवो। हे महाप्रभु, संसार कल्याण करी देवणीमा। जय जगन्नाथ।